వెల్కమ్ టు ఈపీజీ పాఠశాల. ఈపీజీ పాఠశాలాయాः कृते सर्वेभ्यः स्वागतं याहरामि. अद्य नवाह्निकमहाभाष्ये प्रत्याहाराह्निके ऋलुक् सूत्रे लुकारोपदेशस्य तृतीय प्रयोजन विचारः इति पाठ्यांशं प्रस्तौमि. अस्य पाठ्यांशस्य मुख्याः अंशाः लुकारोपदेशस्य प्रयोजनत्रयम् उक्तम्, उपदिष्टस्य लुकारस्य प्रयोजनत्रयमुक्तं. तत्र तृतीयं प्रयोजनं वर्तते प्लुतादि सम्पादनम् इति. प्लुत्याद्यर्थः लुकारोपदेशः इत्युक्तं. प्रत्याख्यात्र तत्प्रयोजनं निराक्रियते. प्रथमः अंशः एकदेश विकृतम् अनन्यवत् इति परिभाषा वर्तते. तया परिभाषया क्लुप्तशिखः इत्यादौ ऋकारबुद्ध्या प्लुतादिकं सम्पादयितुं शक्यते. अतः लुकारोपदेशस्य प्रयोजनं नास्ति इति. अयं प्रथमः अंशः. द्वितीयः अंशः एकदेशविकृतम् अनन्यवत् इति परिभाषा यदि स्वीक्रियेत तर्हि राजकीयम् इत्यादौ दोषः प्रसज्येत इति प्रयोजनवादिना शंका उत्थापिता. तस्य परिहारः प्रत्याख्यातृवादिना स च दोषः परिहृतः. कथम्? एकदेशविकृतम् अनन्यवत् षष्ठीनिर्दिष्टस्य इति. षष्ठीनिर्दिष्टस्य एकदेशविकारः यत्र जायते तत्र अन्यवत् न भवति इति. एवं न्यासं कृत्वा राजकीयम् इत्यत्र दोषः परिहृतः. ततः कृपोरोलः क्लुप् इत्यत्र कृपोरोलः इति सूत्रेण रेफस्य लकारः क्रियते. परन्तु तस्मिन् सूत्रे कृपः इति षष्ठ्यन्तं पदं ऋकारः षष्ठ्यन्तः न भवति. अतः ऋकारबुद्धिः कथम् इति पुनः शंका कृता. तस्य समाधानं किमुक्तं? कृपोरोलः इत्यत्र ऋकारोऽपि षष्ठी निर्दिष्टः इति तत्र समाधानम् उक्तम्. तदनन्तरं प्रत्याख्यात्र किमुक्तम्? अथवा अस्तु पुनरविशेषेण इति. अविशेषेण एकदेशविकृतम् अनन्यवत् तथैव भवतु. तर्हि राजकीयम् इत्यत्र दोषः आगच्छति किल इत्युक्तौ श्रूयमाणनकारान्तः यत्र तत्रैव अयम् अल्लोपः प्रवर्तते इत्युक्त्वा स च दोषः परिहृतः. तदनन्तरं प्रयोजनवादिना सिद्धान्त्येकदेशिना किमुक्तम्? ऋकारः वर्तते किल, तत्र किं वर्तते? क्लुप्तशिखः इत्यत्र ऋकारस्य लुकारः कृतः. परन्तु ऋकारबुद्ध्या प्लुतादिकं क्रियते इति किल भवता उक्तम्. परन्तु गुरोरनृतः इति तत्र निषेधः प्रवर्तते इति शंका कृता. शंकायाः गुरोररवतः गुरोररवतो ह्रस्वस्य एवं रीत्या न्यासं कृत्वा परिहारः कृतः. ततः भाष्यकाराणां
सिद्धान्तः महतः वंशस्तम्भात् लट्वा अनुकृष्यते इति एवं रीत्या समाधानम् उक्तम्। एते अस्य पाठ्यांशस्य मुख्याः अंशाः। उपोद्घातः। लुकारोपदेशस्य त्रीणि प्रयोजनानि उक्तानि। यदृच्छाशब्दार्थः, अशक्तिजानुकरणार्थः, प्लुत्याद्यर्थः, लुकारोपदेशः इति। तृतीयं प्रयोजनं किमुक्तं? प्लुत्याद्यर्थः इति किल? नाम प्लुत, द्विर्वचन, स्वरित एतेषां सम्पादनं प्रयोजनम् इत्युक्तम्। प्रत्याख्यात तत्प्रयोजनं निराकरोति। कथं निराकरोति? एकदेशविकृतमनन्यवत् इति परिभाषां स्वीकृत्य तत्प्रयोजनं निराकरोति। छिन्नपुच्छे शुनि श्वत्व व्यवहारवत् प्रकृते क्लिप् इत्यत्र ऋकारान्तर्गतस्य रेफस्य तत्सदृशः लकारः कृतः। एवञ्च एकदेशस्यैव विकारः जातः। अतः एकदेशविकृतमनन्यवत् इति परिभाषयैव लुकारे ऋकारबुद्ध्या तत्र अच्कार्यं प्लुतादिकं प्रवर्तते। अतः लुकारोपदेशस्य आवश्यकता नास्ति। क्लुप्तशिखः इत्यत्र प्लुतः सिद्ध्यति। क्लुप्तः इत्यत्र अनचि च द्वित्वं सिद्ध्यति। प्रक्लुप्तः इत्यत्र स्वरितोऽपि सिद्ध्यति इति प्रत्याख्यातुः आशयः। कथम् अयं दोषः? नाम प्रयोजनं कथं प्रत्याख्यातम्? एकदेशविकृतम् अनन्यवत् इति परिभाषाम् अङ्गीकृत्य। यदि इयं परिभाषा अङ्गीक्रियेत तर्हि दोषः प्रदर्श्यते। राजकीयम् इत्यत्र अल्लोपः प्रसज्येत इति। कथं? राजकीयम् राजन् शब्दात् छप्रत्ययः एवमेव नकारस्य ककारः आदेशः। केन सूत्रेण? राज्ञः कच। राजन् शब्दात् भवाद्यर्थे छप्रत्ययः भवति, तेन साकं ककारः अन्तादेशः। राजन् ईय छप्रत्ययस्य ईयादेशः। राजन् ईय नकारस्य ककारादेशे राजक् ईय राजकीयम्। भवता किमुक्तम्? एकदेशविकृतम् अनन्यवत्। इदानीं राजन् इत्यत्र केवलम् एकदेशस्य विकारः जातः। तर्हि राजक् बुद्ध्या तत्र अल्लोपः राजक् इत्यत्र राजन् बुद्ध्या अल्लोपो नः इति सूत्रेण अल्लोपः प्राप्नोति इति दोषः दत्तः। तस्य परिहारः कथं कृतः? प्रत्याख्यात्र तेन उक्तम् एकदेशविकृतमनन्यवत् इति किल? तत्र षष्ठीनिर्दिष्टस्य इत्युच्यते। एकदेशविकृतमनन्यवत् षष्ठीनिर्दिष्टस्य इति। षष्ठीनिर्दिष्टस्य यः एकदेशविकारः तत्रैव एकदेशविकृतम् अनन्यवत् इति। अन्यवत् न भवति इति। एवञ्च राजकीयम् इत्यत्र दोषः नास्ति इति। यद्येवं तर्हि
భవతా కిముక్తం ఏకదేశ వికృతం అనన్యవత్ షష్ఠీ నిర్దిష్టస్య ఇతి. తర్హి కృపోరోలః కృపః రః లః కృపః ఇతి షష్ఠీ ధాతుః షష్ఠీ నిర్దిష్టః రుకారः షష్ఠీ నిర్దిష్టः న తర్హి తత్ర ఏకదేశ వికృతం అనన్యవత్ షష్ఠీ నిర్దిష్టస్య ఇది పరిభాషా న ప్రవర్తేత తయా పరిభాషయా నిర్వాహః న స్యాత్ ఇది శంకా కృత ప్రయోజనవాదిన. ప్రత్యాఖ్యాత్రా తస్య సమాధానముక్తం యథా ధాతుః షష్ఠీ నిర్దిష్టః ఏవమేవ రుకారోపి షష్ఠీ నిర్దిష్టః ఇతి. ఏవం సిద్ధాంత్యేకదేశి ప్రత్యాఖ్యాతృ మధ్యే మహాన్ విచారః ప్రవృత్తః తత్సర్వం పాఠ్యాంశే వివ్రియతే. తదనంతరం కిముక్తం కృపోరోలః ఇతి కిల తత్ర కిముచ్యతే కృప్ ఇతి కిల క్లుప్ ఇత్యత్ర రుకారబుద్ధ్యా ప్రవర్తతే ఇతి. తర్హి గురోరనృతః ఇతి ప్లుతః కార్యః ప్లుత విధాయకే సూత్రే కిమస్తి అనృతః ఇతి అస్తి. రుకార భిన్నస్యైవ ప్లుతః ప్రవర్తతే తర్హి క్లుప్తశిఖః ఇత్యాదౌ ప్లుతస్య ప్రాప్తిరేవ నాస్తి ఇది శంకా కృత ప్రయోజనవాదిన. తర్హి తదానీం ప్రత్యాఖ్యాత్రా ఉక్తం తత్ర కిముక్తం ప్రత్యాఖ్యాత్రా ఏవం వర్తతే గురోరనృతః ఇతి సూత్రం వర్తతే మయా తావత్ గురోరరవతః ఇతి న్యాసః క్రియతే. తదుపరి పునః దోషः ఉక్తः. తతః ప్రత్యాఖ్యాత్రా ఉక్తం గురోరరవతో హ్రస్వస్య ఇతి. ఏవం రీత్యా ప్రయోజనం ప్రత్యాఖ్యాతం. అంతే సిద్ధాంతినా ఉక్తం మహతః వంశస్తంభాత్ లట్వా అనుకృష్యతే మహాంతం ప్రయత్నం కృత్వా అల్పం ఫలం సాధితం అతః ఏతత్ నోచితం ఇది లుకారోపదేశః పృచ్ఛాద్యర్థః ఇది ప్రయోజనం స్థాపయామాస. కశ్చిత్ లుకారోపదేశస్య యాని ఉపదిష్టస్య లుకారస్య యాని ప్రయోజనాని ఉక్తాని తాని ప్రత్యాఖ్యాతుం ప్రయతతే. ప్రథమం ప్రయోజనం ప్రత్యాఖ్యాతం న సంతి యదృచ్ఛా శబ్దాః ఇతి. ద్వితీయం ప్రయోజనం ప్రత్యాఖ్యాతం తథాపి నిరాకృతం ప్రయోజనవాదిన. నామ అశక్తిజానుకరణ స్థలే ప్రయోజనాయ లుకారోపదేశః కర్తవ్యః ఆవశ్యకః ఇతి. తత్సమాప్తం. ఇదానీం తృతీయం ప్రయోజనం. తృతీయం ప్రయోజనం ప్లుతాది సంపాదనం. తత్ నిరాకర్తుం ప్రత్యాఖ్యాత ప్రయతతే. నిరాకరణం నిరాకరణమిత్యుక్తౌ కస్య నిరాకరణం? ప్రయోజనస్య నిరాకరణం. యది ప్రయోజన జ్ఞానం నాస్తి తర్హి నిరాకరణ జ్ఞానం అస్మాకం న భవతి. అభావ బుద్ధిం ప్రతి ప్రతియోగి జ్ఞానస్య కారణత్వం కిల ఘటాభావ జ్ఞానం ప్రతి ఘట జ్ఞానం కారణం భవతి. ఏవమేవ ప్రకృతే ప్రయోజనాని నిరాక్రియంతే. తృతీయం ప్రయోజనం నిరాక్రియతే. అవాంతరాని త్రీణి ప్రయోజనాని సంతి. పరంతు తాని ప్రయోజనాని అవాంతరాని కాని ఇది అస్మాభిః జ్ఞాతవ్యం. అతయేవ పునరేకవారం సంగ్రహేణ తాని ప్రయోజనాని స్మార్యంతే. ఏతత్ పునరుక్తిః ఏతద్వచనం పునరుక్తివచనమితి నైవ మంతవ్యం. కిముక్తం తత్ర
అవాంతర ప్రయోజనాని లుకారోపదేశస్య త్రీణి ఉక్తాని. క్లుప్త శిఖః తత్ర ప్లుత సంపాదనం ఏకం ప్రయోజనం. క్లుప్తా శిఖా యస్య సహ కృపోరోలః ఇతి సూత్రేణ ऋकारस्य लुकारः कृतः. क्लिप् तत्र कृपोरोलः यदि ते तत्र केन सूत्रेण प्लुतः कार्यः गुरोरनृतोऽनञ्चस्याप्येकैकस्य प्राचाम् इति सूत्रेण. प्लुतः कस्य भवति? अचः भवति. यदि लुकारः न स्यात् तर्हि तस्य अष्ट्वं न स्यात्, तर्हि प्लुतः न सिद्ध्येत्. तदर्थं लुकारोपदेशः. द्वितीयं क्लुप्तः अनचि च इति सूत्रेण यरः द्वित्वं कार्यम्. अचः परस्य यरः विकल्पेन द्वित्वं विधीयते. क्लुप्तः कृपधातोः कृपोरोलः अनन्तरं निष्ठा प्रत्ययः पकारस्य अचः परत्वेन द्वित्वं प्रयोजनम्. तृतीयम् अवान्तर प्रयोजनं किमुक्तं? प्रक्लुप्तः प्रपूर्वात् तत्र कृपधातुः अंतर्भावित न्यर्थात् कृतप्रत्ययः तप्रत्यये प्रक्लुप्तः. तत्र किं कार्यम्? उदात्तादनुदात्तस्य स्वरितः इति. स्वरितः कर्तव्यः. स्वरितः इत्युक्तौ कस्य भवति? अचः प्रवर्तते. एवञ्च एवं रीत्या अवान्तर प्रयोजनानि त्रीणि उक्तानि. अतएव किमुक्तं? प्लुत्याद्यर्थः लुकारोपदेशः इति. इदानीं तेषां प्रयोजनानां क्रमशः निराकरणं क्रियते प्रत्याख्यात्र. प्रत्याख्याता वदति एकदेश विकृतमनन्यवत् इति अस्ति काचित् परिभाषा. एकदेश विकृतम् अनन्यवत्. एकदेश विकृतम् अन्यवत् न भवति. नाम अन्य सादृश्य निषेधे अन्यत्वाभावः सुतरां सिद्ध्यति इति एकदेश विकृतम् अनन्यवत्. छिन्नपुच्छे शुनि यथा अवयव नाशेऽपि तत्र श्वा इति यथा व्यवहारः वर्तते, एकदेशस्य विकारेऽपि तत्त्वेन यथा व्यवहारः वर्तते, तथा शास्त्रेऽपि एकदेश विकारेऽपि तथैव व्यवहारः वर्तते इति एकदेश विकृतम् अनन्यवत् इति परिभाषायाः अर्थः. कथम् इयं परिभाषा सिद्धा इत्युक्तौ तिङतिङः इति एकं सूत्रमस्ति. अतिङन्तात् परं तिङन्तं निहन्यते इति. रामौ पश्य अति तिङन्त भिन्नं सुबन्तं पदं भवति रामौ इति. ततः परस्य तिङन्तस्य निघातः. परन्तु कार्यकालपक्षे संज्ञापरिभाषयोः विधिदेशीयत्वम्. अतः राम प्लस औ, रामशब्दात् द्विवचने प्रथमाद्विवचने औ प्रत्यये राम औ. अत्र पदसंज्ञा नैव कृता. कार्यकालपक्षे आदौ प्रथमतः वृद्धिः कृता. वृद्धिरेचि वृद्धौ कृतायां रामौ. इदानीं कथमस्ति? एकादेशेन पूर्वपरयोः एकः आदेशः वृद्धिः औकारः. राम औ रामौ. अत्र पदात् परस्य तिङन्तस्य निघातः विधेयः. रामौ इति पदं भवितुमर्हति वा न वा? सुबन्तं नास्ति. औ एकादेशेन अकार औकारयोः सन्धिकरणेन औकारः निष्पन्नः. राम
इत्यस्य तदादित्वं नास्ति यस्मात् स्नुप्रत्ययः कृतः तदादित्वं नास्ति। औ इत्यस्य प्रत्ययत्वं नास्ति सुत्वं नास्ति तर्हि पदत्वं नास्ति निघातो न स्यात् एतादृशस्थलेषु। तदर्थं किमुक्तम् एकदेश विकृतमनन्यवत् एकदेशस्य विकारेपि सः अन्यवत् न भवति इति। एवञ्च यदि इयं परिभाषा न स्यात् सुबन्त तदादित्वाभावेन रामौ पश्य इत्यादि स्थले निघातः न भवेत् अयं दोषः। तदर्थम् एकदेश विकृतं तादृश प्रयोजन संपादनाय न केवलं तदेव अन्यानि सन्ति बहूनि प्रयोजनानि। तदर्थम् एकदेश विकृतम् अनन्यवत् इति परिभाषा स्वीकृता वर्तते। रामौ इत्यत्र पदत्व संपादनाय भवता किमुच्यते एकदेश विकृतम् अनन्यवत् इति। अन्तादिवच्य इति सूत्रमस्ति किल। योऽयमेकादेशः सः पूर्वस्य अन्तवत् स्यात् परस्य आदिवत् स्यात् पूर्वान्तवद्भावः एवमेव परादिवद्भावः पूर्वान्तवद्भावेन तदादित्वं परादिवद्भावेन सुत्वम् एवञ्च उभयोः संपादनेन सुबन्त तदादित्वेन पदसंज्ञा सिद्ध्यति किल इत्युक्तौ अन्तादिवच्य इति सूत्रेण धर्मद्वयस्य अतिदेशः न भवति। उभयत आश्रयणे नान्तादिवत् बहुवारम् आगतं किल। उभयत आश्रयणे अन्तादिवद्भावः अन्तादिवच्य इति सूत्रस्य प्रवृत्तिः न भवति। अतः अन्तादिवच्य इति सूत्रेण रामौ इत्यादौ कार्यकालपक्षे पदत्व संपादनं न सुलभम्। अतः एकदेश विकृतम् अनन्यवत् इति परिभाषा स्वीकृता। एकदेश विकृतम् विकृत शब्दः भावक्तान्तः विकृत इत्यस्य विकारः इत्यर्थः। एकदेश विकृतम् एकदेशे विकृतं यस्य तत् एकदेश विकृतम्। को वा अर्थः एकदेशे विकार एकदेशे एकदेश विकार विशिष्टः इत्यर्थः। एकदेश विकार विशिष्ट अन्यपदार्थः किल। एकदेशे विकृतं यस्य तत् नाम एकदेशे विकारः यत्र जातः सः अनन्यवत् अन्यवत् न भवति इत्यर्थः। अन्यवत् न अन्यवत् अनन्यवत् न अन्यवत् अनन्यवत् नाम अन्य सादृश्यं निषिध्यते। एकदेश विकार विशिष्टस्य अन्य सादृश्यं निषिध्यते। अन्य सादृश्यमेव निषिध्यते इत्युक्तौ अन्यत्वं सुतरां नास्ति इत्यर्थः आगच्छति। अनया परिभाषया क्लुप्तशिखः क्लुप्तः प्रक्लुप्तः इति स्थलत्रये लुकारस्य अस्त्वप्रयुक्त कार्याणि संपादयितुं शक्यन्ते। कथम् इति चिन्तयामः। क्लुप्तशिखः क्लुप्तः इत्यादौ एकदेश विकृतमनन्यवत् इति परिभाषया लुकारे ऋकार बुद्ध्या प्लुतादिकं संपादनीयम्। कथम् क्लुप्तशिखः क्लुप्ता शिखा यस्य सः कृप धातुः कृपोरोलः इति किल सूत्रम्। पूर्वं बहुवारं प्रयोजन प्रतिपादन संदर्भे
मया स्पष्टीकृतम्। कृपोरोलः कृपः रः लः योगद्वयमिदं सूत्रम्। कृपः रः लः नाम कृपेः रेफस्य लकारः भवति। कथं? कृपधातोः लटि प्रथमपुरुषैकवचने कर्पते इति जाते रेफस्य लकारे कल्पते इति। एवं द्वितीयः योगः कृप ऊः रः लः। कृप इति लुप्तषष्ठीकं पदम्। कृपेः यः ऋकारः वर्तते तद्घटक रेफस्य नाम रेफसदृशस्य लकारः भवति नाम लकारसदृशः भवति। एवं रीत्या क्लिप् जातम्। इदानीं कृप् इत्यत्र ऋकारान्तर्गतः यः रेफः तस्य लकारः जातः नाम एकदेशस्य विकारः अत्र आगतः। एकदेशस्य विकारः जातः। एकदेश विकारे अन्यवत् न भवति। यदि अन्यवत् न भवति तर्हि क्लुप्तशिखः इत्यत्र लुकारे ऋकार बुद्ध्या तत्र अच्कार्यं गुरोरनृतोऽनञ्चस्याप्येकैकस्य प्राचाम् इति सूत्रेण प्लुतः सिद्ध्यति। एवञ्च क्लुप्तशिखः इत्यत्र प्लुतसम्पादनाय लुकारोपदेशस्य आवश्यकता नास्ति इति। एवं रीत्या अवान्तरप्रयोजनेषु त्रिषु प्रथमम् अवान्तरप्रयोजनं प्रत्याख्यात्र निरस्तं वर्तते। प्रथमम् अवान्तरप्रयोजनं निराकृतम्। द्वितीयम् अवान्तरप्रयोजनं किं वर्तते? क्लुप्तः। कृपेः क्तप्रत्ययः कृतः। कृपोरोलः ऋकारान्तर्गतस्य रेफसदृशस्य लुकारः कृतः। एवञ्च अत्रापि अनचि च अचः परस्य ऋकारबुद्ध्या अचः परस्य यरः नाम पकारस्य द्वित्वेन क्लुप्तः क्लुप्तः पकारद्वयम्। एवञ्च यदमपि लुकारोपदेशस्य प्रयोजनम् इति यदुक्तं तदपि निराकृतम्। तृतीयं प्रयोजनं किं वर्तते? तत्र क्लुप्तशिखः इति प्रथमं प्रयोजनं, क्लुप्तः इति द्वितीयं प्रयोजनं, तृतीयं प्रयोजनं किं भवति इत्युक्तौ प्रक्लुप्तः इति। प्रक्लुप्तः कृपेः अन्तर्भावितन्यर्थात् क्तप्रत्ययः। प्रा इति उदात्तः भवति। प्रशब्दगतः अकारः उदात्तस्वरकः भवति। कथं? निपाता आद्युदात्ताः इति सूत्रेण आद्युदात्तत्वम्। क्लुप् तत्र लुकारः अपि धातुस्वरेण उदात्तः भवति। अनन्तरं निष्ठाप्रत्ययः कृतः। प्रत्ययस्वरेण लुकारस्य अनुदात्तत्वम्। इदानीं प्राक्लुप्त कुगतिप्रादयः समासः कृतः। समासस्वरेण प्र इत्यत्र यः अकारः वर्तते तस्य अकारस्य अनुदात्तत्वं प्राप्नोति। तदानीं गतिरनन्तरः। अनेन सूत्रेण प्रकृतिभावः पूर्वपदप्रकृतिभावः। तेन पूर्वपदप्रकृतिभावेन उदात्तत्वमेव, तस्य अनुदात्तत्वस्य प्रसक्तिः नास्ति। इदानीं प्र उदात्तः उदात्तादनुदात्तस्य स्वरितः इति। अनेन सूत्रेण
ఉదాత్తాదనుదాత్తస్య అచః స్వరితః. స్వరితత్వం కస్య భవతి? అచః భవతి. యది లుకారः అచ్ భవతి తర్हि స్వరితత్వ ప్రాప్తిः కథం इति किल प्रयोजनवादिना उक्तम्. इदानीम् एकदेश विकृतमनन्यवत् एकदेशस्य विकारः जातः स च अन्यवत् न भवति. अतः ऋकारबुद्ध्या तत्र स्वरितः भवत्येव. अतः त्रीणि अवान्तर प्रयोजनानि प्रकारान्तरेण सिद्धानि अन्यथा सिद्धानि. अतः प्लुत्याद्यर्थः लुकारोपदेशः इति यद्वर्तते तत् प्रत्याख्यात्र निरस्तं वर्तते. प्रत्याख्यात्र किमुक्तम्? एकदेश विकृतमनन्यवत् इति परिभाषया सर्वाणि प्रयोजनानि साधयितुं शक्यन्ते इत्युक्तम्. यदि इयं परिभाषा अंगीक्रियेत तर्हि राजकीयम् अत्र दोषः आगच्छति. राजकीयम् राज्ञः कच भवाद्यर्थे राजन् शब्दात् छ प्रत्ययः नकारस्य ककारः अन्तादेशः. राजकीयम् राजन् राजक् जातम्. एकदेशस्य विकारः जातः. तर्हि अन्यवत् न भवति. तर्हि राजन् इत्यस्य स्थाने राजक् इति. इदानीं राजक् एकदेश विकृतमनन्यवत् इति परिभाषया राजक् इत्यत्र राजन् बुद्धिः आगता. ज्ञातं किल? राजक् इत्यत्र राजन् बुद्धिः जाता. यदि राजन् बुद्धिः जायते तर्हि नान्तं भवति अन्नन्तं भवति. तदानीम् अल्लोपोनः अंगावयव असर्वनामस्थान यजादि स्वादि परः यः अन् तस्य अकारस्य लोपः विधीयते. अल्लोपोनः इति सूत्रेण अंगावयव असर्वनाम यजादि स्वादिपरः नाम भसंज्ञायां सत्याम् इत्यर्थः. इदानीं राजक् इत्यस्य राजन् बुद्धिः जाता. तर्हि अल्लोपोनः इति सूत्रेण कः प्रवर्तते? राजक् इत्यत्र अल्लोपः प्रवर्तते. एकदेश विकृतमनन्यवत् इति परिभाषायाः राजकीयम् इत्यत्र अल्लोपापत्तिः दोषः इति केनचित् एकदेशिना अयं दोषः एकदेश विकृतमनन्यवत् इति परिभाषायाः उपरि अयं दोषः प्रदर्शितः. एकदेश विकृतमनन्यवत् इति परिभाषया किल प्रयोजनानि प्रत्याख्यातानि. परन्तु तस्याः परिभाषायाः कुत्र दोषः आपतति? राजकीयम् इत्यत्र. इदानीं प्रत्याख्यानवादी तं दोषं परिहरति. एकदेश विकृतमनन्यवत् षष्ठी निर्दिष्टस्य इति. षष्ठी निर्दिष्टस्य यत्र एकदेश विकारः जायते तत्रैव सः अन्यवत् न भवति इति. एकदेश विकृतमनन्यवत् षष्ठी निर्दिष्टस्य प्रकृते अल्लोपोनः इत्यत्र अनः इति षष्ठी निर्दिष्टः किल. अल्लोपः अनः अनः इति षष्ठी निर्दिष्टः. एवञ्च राजकी राजन् बुद्धेः जातत्वेपि अकि अन्त्वबुद्धिः नास्ति. यदि अन्त्वबुद्धिः नास्ति
तर्हि अनन्तत्वाभावेन अल्लोपो नः इति अल्लोपस्य प्रसक्तिरेव नास्ति इति एवं रीत्या प्रत्याख्यात्र अयं दोषः परिहृतः। राजकीयम् इत्यत्र दोषवारणाय अल्लोपवारणाय किमुक्तम्? एकदेशविकृतमनन्यवत् षष्ठी निर्दिष्टस्य इति किल। यदि एवमुच्यते तर्हि अन्यत्र दोषः आगच्छति इति सिद्धान्त्येकदेशी दोषं प्रदर्शयति। कुत्र? कृपोरोलः अस्ति किल, तत्र कृपः इति षष्ठी निर्दिष्टः, धातुरेव षष्ठी निर्दिष्टः, ऋकारः षष्ठी निर्दिष्टः न भवति। अतः क्लुप्तशिखः इत्यादौ ऋकारबुद्ध्या अस्त्वप्रयुक्तकार्यं लुकारे कथं प्रवर्तते इति सिद्धान्त्येकदेशिनः शंका वर्तते। एवं च क्लुप्तशिखः इत्यादौ प्लुतादिकं न सिद्ध्यते, अतः तदर्थं लुकारोपदेशः अवश्यम् अपेक्षते किल इति सिद्धान्त्येकदेशिनः इयं शंका। प्रत्याख्यात समादधाति कृपोरोलः इत्यत्र भवदुक्तरीत्या धातुः षष्ठी निर्दिष्टः अंगीकरोमि, परन्तु तत्र योगद्वयमस्ति। कृपः राः लः अयमेकः योगः। कृप वुः राः लः इति द्वितीयः योगः, पूर्वम् उपपादितं मया। कृप इति लुप्तषष्ठीकं पदम्। कृपेः यः रेफः वर्तते तद्घटितः यः ऋकारः तस्य लकारसदृशः लुकारः भवति। रेफघटितस्य ऋकारस्य लुकारः भवति। कृप वुः राः लः कृपेः यः रेफः तद्घटितस्य ऋकारस्य लुकारः भवति। इदानीं ऋकारोऽपि षष्ठी निर्दिष्टः, एवञ्च ऋकारस्य षष्ठी निर्दिष्टत्वेन एकदेशविकृतमनन्यवत् षष्ठी निर्दिष्टस्य इति परिभाषया क्लुप्तशिखः इत्यादौ निर्वाहः भवति। प्लुतादिकं सम्पादयितुं शक्यते, अतः तदर्थं लुकारोपदेशः नापेक्ष्यते इति प्रत्याख्यातुः आशयः। प्रत्याख्यात एतावत्पर्यन्तं न्यासं कृत्वा नाम एकदेशविकृतमनन्यवत् इति परिभाषास्थाने एकदेशविकृतमनन्यवत् षष्ठी निर्दिष्टस्य इति एवं रीत्या वचनान्तरं कृत्वा राजकीयम् इत्यादौ दोषं परिहृतवान्। इदानीं वदति अथवा पुनरस्तु अविशेषेण इति। अविशेषेण अस्तु नाम एकदेशविकृतमनन्यवत् षष्ठी निर्दिष्टस्य इति मास्तु। एकदेशविकृतमनन्यवत् तावन्मात्रमेव भवतु। यदि तावन्मात्रं स्यात् तर्हि पूर्वं दोषः उक्तः, स च दोषः स्मार्यते। इदानीं कः दोषः उक्तः? सिद्धान्त्येकदेशी तं दोषं स्मारयति। कुत्र दोषः उक्तः? राजकीयम्। यदि केवलम् एकदेशविकृतमनन्यवत् तावन्मात्रमेव स्यात् तर्हि राजक् इत्यत्र राजन् बुद्ध्या
अल्लोपोनः इति सूत्रेण अल्लोपः प्राप्नुयात् इति किल दोषः। एकदेशविकृतमनन्यवत् इत्युक्तौ भवता किमुच्यते? अथवा पुनरस्तु अविशेषेण। यदि अविशेषेण स्यात् राजकीयम् इत्यत्र अल्लोपरूपदोषः तदवस्थ एव किल इति सिद्धान्त्येकदेशी पृच्छति। तर्हि तत्र राजकीयम् इत्यत्र दोषवारणं कथम्? एकदेशविकृतमनन्यवत् तावन्मात्रमस्ति इत्युक्तौ दोषः वार्यते श्वयुवमघोनामतद्धिते इति किल सूत्रम्। श्वयुवमघोनाम् अतद्धिते अतिद्धते परे श्वन् युवन् मघवन् एतेषां सम्प्रसारणं विधीयते। अतद्धिते परे शुनः इत्यादिकं किल मघोनः। तत्र एकम् अपरं सूत्रमस्ति मघवा बहुलम्। मघवा मघवन् इत्यस्य तृ इति अन्तादेशः उच्यते विधीयते मघवत् इति। इदानीं मघवन् मघवत् जातम् एकदेशविकृतमनन्यवत्। अत्रापि एकदेशविकृतमनन्यवत् इति परिभाषया मघवत् इत्यस्य मघवन् बुद्धेः जातत्वेन मघवन् बुद्ध्या तत्र श्वयुवमघोनामतद्धिते इति सम्प्रसारणं प्राप्नोति। तद्वारणाय भाष्ये किमुक्तम् इत्युक्तौ श्वादीनां सम्प्रसारणे नकारान्तग्रहणम् अनकारान्तप्रतिषेधार्थम् इति। श्वादीनां सम्प्रसारणे नकारान्तग्रहणं कर्तव्यम्। किमर्थम्? स्वादीनां सम्प्रसारणे नकारान्तग्रहणम् अनकारान्तप्रतिषेधार्थम्। योऽयम् अनकारान्तः वर्तते तस्य प्रतिषेधाय। कुत्र अनेन किं लभ्यते? श्रूयमान नकारान्तः योऽयं भवति नाम अतिदेशेन यत्र नकारान्तत्वं यत्र अतिदिश्यते तादृशस्थले सम्प्रसारणं मास्तु इति। नकारान्तग्रहणम् अल्लोपोनः इत्यत्रापि अनुवर्तते। एवञ्च योऽयं श्रूयमान नकारान्तः तत्रैव अल्लोपः प्रवर्तते। इदानीं राजकीयम् इत्यत्र राजन् राजक् इत्यत्र राजन् बुद्धिः जाता, परन्तु श्रूयमान नकारान्तो वा न। श्रूयमान नकारान्तत्वाभावेन राजकीयम् इत्यत्र अल्लोपापत्तिः नास्ति इति। एवं रीत्या प्रत्याख्यात्र अयम् अल्लोपापत्तिरूपदोषः परिहृतः। इदानीं किमुक्तं प्रत्याख्यात्र? क्लुप्तशिखः इत्यादौ लुकारे ऋकारबुद्ध्या प्लुतादिकं प्रवर्तते इति। प्लुतः प्रवर्तते इति किल क्लुप्तशिखः। परन्तु केन सूत्रेण प्लुतः कर्तव्यः? गुरोरनृतोऽनञ्चस्याप्येकैकस्य प्राचाम् इति किल सूत्रं, प्लुतविधायकं सूत्रम्। अनृतः गुरोः, अनृतः नाम ऋकारभिन्नस्य गुरोः। भवता किमुच्यते? ऋकारबुद्ध्या प्लुतः क्रियते नाम अयं ऋकारः। तर्हि अनृतः इति प्रतिषेधः प्रवर्तते। तर्हि क्लुप्तशिखः इत्यत्र प्लुतसम्पादनं कथम् इति केन पृष्टं? सिद्धान्त्येकदेशिना। अतः क्लुप्तशिखः इत्यादौ प्लुतादिकं
न प्राप्नोति तदर्थं लुकारोपदेशः आवश्यकः किल इति सिद्धान्त्येकदेशिनः अभिप्रायः। एवं सिद्धान्त्येकदेशिना दोषे दत्ते सति प्रत्याख्यात वदति प्लुतविधायकं सूत्रं किं गुरोरनृतोऽनञ्च स्याप्येकैकस्य प्राचाम् इति किल। तत्र न्यासः क्रियते मया गुरोरनृतः इति स्थाने कथं न्यासः क्रियते गुरोररवतः इति न्यासः क्रियते। गुरोररवतः इति गुरोररवतः नाम रः अस्यास्तीति रवान् रेफः अवयवः अस्यास्तीति रवान् न रवान् अरवान् तस्य अरवतः रेफरहितस्य। अत्र ऋकारबुद्ध्या प्रवर्तते। कुत्र प्रवर्तते? लुकारे। लुकारः रेफवान् वा न, अतः रवान् न भवति, अरवान् भवति। अतएव गुरोररवतः इति न्यासेन तत्र ऋकारबुद्ध्या लुकारे प्लुतः सिद्ध्यति। तर्हि दोषः आपतति कुत्र? होतृकारः, होतृ प्लस ऋकारः सवर्णदीर्घः कृतः होतृकारः इति। तत्र प्लुतः कर्तव्यः गुरोरनृतोऽनञ्च स्या इति सूत्रेण। इदानीं सूत्रं तथा नास्ति। कथमस्ति? गुरोररवतः इति वर्तते। अयं ऋकारः कीदृशः भवति? रवान् भवति। रवतः प्लुतः न भवति। तर्हि होतृकारः इति स्थले कथं प्लुतस्य प्राप्तिः इति पुनः सिद्धान्त्येकदेशिनः शङ्का। प्रयोजन प्रत्याख्यात पुनः न्यासान्तरं करोति। होतृकारः इत्यत्र गुरोररवतः इत्युक्तौ प्लुतः न प्रवर्तते, अतः न्यासान्तरं कर्तव्यं गुरोररवतः इति किल। इदानीम् उच्यते गुरोररवतो ह्रस्वस्य इति। ह्रस्वस्य इत्यपि योज्यते। गुरोः अरवतः ह्रस्वस्य, अरवतः ह्रस्वस्य। होतृकारः इति इत्यत्र किल दोषः शङ्कितः। अयं ऋकारः यद्यपि रवान् रेफवान् तथापि ह्रस्वो वा न। गुरोः अरवतः ह्रस्वस्य। अयं ह्रस्व, अयं दीर्घः कीदृशः? रवान् अरवतः ह्रस्वस्य। अयं ह्रस्वः न भवति, अरवतः ह्रस्वस्य इति। अयं दीर्घः रवान् दीर्घः भवति। तत्रैव निषेधः। अतः रवतः ह्रस्वस्य निषेधः। एवञ्च होतृकारः इत्यत्र प्लुतः सिद्ध्यत्येव। एवं रीत्या प्रत्याख्यानवादी होतृकारः इत्यत्रापि प्लुतं साधितवान्। कथं? गुरोररवतः ह्रस्वस्य इति न्यासं कृत्वा। गुरोररवतः इति आद्यः न्यासः। अरवतः गुरोः प्लुतः भवति, अरवतः इति। अरवतः ह्रस्वस्य इति किल।
कस्य निषेधः भवति? गुरोः अरवतः ह्रस्वस्य इति। ह्रस्वस्थले एव अयं निषेधः। प्रकृते होतृकारः इति ह्रस्वस्थलं न भवति, अतः तत्र अस्य निषेधस्य प्राप्तिः नास्ति इति। एवं रीत्या प्रत्याख्यानवादी एकदेशविकृतमनन्यवत् इति परिभाषयैव सर्वं सम्पाद्य प्रयोजनानि निराकृतवान्। एवं स्थिते भाष्यकाराः नाम सिद्धान्ती वदति, भवता किमुक्तम्? एकत्र दोषः, तत्र दोषवारणाय न्यासः कृतः, पुनः अपरत्र दोषः, तद्दोषवारणाय न्यासान्तरं स्वीकृतम्। अर्थात् महान् प्रयत्नः कृतः। अल्पस्य प्रयोजनस्य सम्पादनाय महान् प्रयत्नः कृतः। एतादृशम् उचितं वा? एकवारं पश्यतु इति सिद्धान्ती कथयति। किं कथयति पश्यन्तु। स एष सूत्रभेदेन लुकारोपदेशः प्लुत्याद्यर्थः सन् प्रत्याख्यायते सैषा महतो वंशस्तंभात् लट्वानुकृष्यते। महता प्रयत्नेन लुकारस्य यानि प्रयोजनानि मया उक्तानि तानि प्रत्याख्यातानि। तत् कीदृशं भवति? महतः वंशस्तंभात् लट्वा अनुकृष्यते। वंशस्तंभात् प्रासादात् प्रेक्षते, स्मर्यते कारक प्रकरणे। प्रासादात् प्रेक्षते, तत्र ल्यब्लोपे प्रासादमारुह्य प्रेक्षते। प्रासादम् आरुह्य प्रेक्षते इति। एवमेव ल्यब्लोपे पंचमी अत्र। महतः वंशस्तंभात्, वंशस्तंभम् अवलम्ब्य, महान्तं वंशस्तंभम् अवलम्ब्य वृक्षस्य अग्रभागे कश्चन पक्षिविशेषः अल्पः एतावत् परिमाणकः पक्षिविशेषः लट्वा सः वर्तते। अत्यन्तम् अग्रभागे वर्तते। सः तर्हि अयं किं कृतवान्? महान्तं वंशस्तंभम् आनीय लट्वां ताम् आनीतवान्। परन्तु महान्तं प्रयत्नं कृतवान्। फलं कीदृशं जातम्? अल्पं फलम्, अल्पः पक्षिविशेषः। अल्पस्य पक्षिविशेषस्य सम्पादनाय एतावान् प्रयत्नः, एतावान् प्रयासः आवश्यको वा इति भाष्यकाराः सिद्धान्ती परिहासं करोति। भवता तथैव कृतम्। अल्प प्रयोजनाय किं कृतम्? गुरोरनृतः इत्यस्य स्थाने गुरोररवतः, पुनः गुरोररवतो ह्रस्वस्य इति। गुरोरनृतः इति स्थाने गुरोररवतो ह्रस्वस्य। एवं न्यासः पुनः न्यासः, एतत् सर्वं कृत्वा अल्पं फलं भवता सम्पादितम्। तदपेक्षया लुकारोपदेश एव वरं भवति। अतः लुकारोपदेशस्य अशक्तिजानुकरणस्थले कार्यसम्पादनं प्रयोजनं भवति लुतक इति। अशक्त्या केनचित् लुतक इत्युक्तम् अथवा कयाचित्, तत्र अश्वप्रयुक्त कार्यसम्पादनं फलम्। एवमेव अत्र प्लुत द्विर्वचन स्वरित सम्पादनमपि। प्लुत सम्पादनं कुत्र? क्लुप्तशिखः। क्लुप्तः इत्यत्र द्विर्वचन सम्पादनं, प्रक्लुप्तः इत्यत्र स्वरित सम्पादनं, स्वरितत्व सम्पादनं। एवं रीत्या लुकारोपदेशस्य त्रीणि प्रयोजनानि उक्तानि न सन्ति यदृच्छा शब्दाः। एवं रीत्या प्रथमं प्रयोजनं प्रत्याख्यातं, परन्तु द्वितीयं प्रयोजनं
एवं तृतीयं प्रयोजनं प्रयोजनद्वयम् अवशिष्टं प्रयोजनद्वयस्य कृते लुकारोपदेशः आवश्यकः।